श्री गायत्री कवचम्। ॐ नारद उवाच स्वामिन् सर्वजगन्नाथ संशयोऽस्ति मम प्रभो चतुष्षष्टिकलाभिज्ञ पातकाद्योगविद्वर मुच्येत केन पुण्येन ब्रह्मरूप कथं भवेत् देहश्च देवतारूपो मन्त्ररूपो विशेषतः कर्म तच्छ्रोतुमिच्छामि न्यासं च विधिपूर्वकम् ऋषिश्चन्दोदिदैवं च ध्यानं च विधिवत् प्रभो। श्रीनारायण उवाच अस्त्येकं परमं गुह्यं गायत्री कवचं तथा पठनाद्धारणान्मर्त्य सर्वपापैः प्रमुच्यते सर्वान् कामानवाप्नोति देवी रूपश्च जायते गायत्री कवचस्यास्य ब्रह्म विष्णु महेश्वर ऋषयो ऋग्यजुस्सामाथर्वश्चन्दांसि नारद ब्रह्मरूपा देवतोक्ता गायत्री परमा कला तद्बीजं भर्ग इत्येषा शक्तिरुक्ता मनीषिभिः कीलकं च धियप्रोक्तं मोक्षार्थे विनियोजनं चतुर्भिर्हृदयं प्रोक्तं त्रिभिर्वर्णैः चतुर्भिस्याच्छिका पश्चात् त्रिभिस्तु कवचं स्मृतं चतुर्भिर्नेत्रमुद्दिष्टं चतुर्भिः स्यात् तदस्तकम् अथ ध्यानं प्रवक्ष्यामि साधकाभीष्टदायकम् मुक्ता विद्रुमहेमनीलधवलच्छायैर्मुखैस्त्रीक्षणैर्युक्तामिन्दुनिबद्धरत्नमुकुटां तत्त्वार्थवर्णात्मिकाम् गायत्रीं वरदाभयाङ्कुशकशा शुभ्रं कपालं गुणम् शङ्खं चक्रमथारविन्दयुगलं हस्तैर्वहन्ती भजे गायत्री पूर्वतः पातु सावित्री पातु दक्षिणे ब्रह्मसन्ध्या तु मे पश्चात् उत्तरस्यां सरस्वती पार्वती मे दिशं रक्षेत् पावकी जलशायिनी यातु दानी दिशं रक्षेत् यातु दानभयङ्करी पावमानी दिशं रक्षेत् पावमानविलासिनी दिशं रौद्रीं च मे पातु रुद्राणी रुद्ररूपिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद् वैष्णवी तथा एवं दशदिशो रक्षेत् सर्वाङ्गं भुवनेश्वरी तत्पदं पातु मे पादो जङ्गे मे सवितुः वरेण्यं कटिदेशे तु नाभिं भर्गस्तथैव च देवस्य मे तद्हृदयं धीमहीति च गल्लयो धियपदं च मे नेत्रे यपदं मे ललाटकं न पातु मे पदं मूर्ध्नि शिखायां मे प्रचोदयात् तत्पदं पातु मूर्धानं सकार पातु भालकं चक्षुषी तु विकारार्णस्तुकारस्तु कपोलयो नासापुटं वकारार्णो रेकारस्तु मुखे तथा निकार ऊर्ध्वमोष्टं तु यकारस्तदरोष्टकम् हास्यमध्ये बकारार्णोर्गोकारश्चुबुके तथा देकारकण्ठदेशे तु वकारस्कन्धदेशकम् सकारो दक्षिणं हस्तं धीकारो वामहस्तकं मकारो हृदयं रक्षेत् धिकार उदरे तथा धिकारो नाभिदेशे तु योकारस्तु कटिं तथा गुह्यं रक्षतु योकार ऊरुदौ न पदाक्षरम् प्रकारो जानुनी रक्षेत् चोकारो जङ्गदेशकम् दकारं गुल्फदेशे तु थकारपदयुग्मकम् तकारो व्यञ्जनं चैव सर्वाङ्गे मे सदावतु इदं तु कवचं दिव्यं बाधाशतविनाशनं चतुष्षष्टिकलाविद्यादायकं मोक्षकारकं मुच्यते सर्वपापेभ्यः परं ब्रह्मादिगच्छति पठनात् श्रवणात् वापि गोसहस्रफलं लभेत् इति श्रीदेवी भागवते महापुराणे द्वादशस्कन्धे गायत्री मन्त्रकवचं नाम तृतीयोऽध्यायः।